एषा कथा ऐर्लैंड देशस्य डनगनोन इत्यस्मिन् पट्टणे आरप्स्यते सप्तषष्ट्युत्तर अष्टादशशततमे वर्षे अक्टोबर मासस्य अष्टाविंशति दिनांके एकस्मिन् सामान्य कुटुंबे एका स्त्री शिशुः जनिं प्राप्तवती सा एव मार्गरेट एलिजाबेथ ग्रेट एलिजाबेथ लंडन नगरस्य सुखकर जीवनं त्यक्त्वा सत्यस्य अपि च आत्मज्ञानस्य अन्वेषणाय दूरस्थं भारतं प्रति कथं आकर्षिता इति दर्शयति एतत् साक्ष्यचित्रम् अपि च अस्मिन् देशे स्वजीवनं दीनानां सेवायै समर्पितवती भारतीय जनमनसि नक्षत्रवत् विराजते इति दर्शयति एतत् साक्ष्यचित्रम् विदेश जाते भामिनी विरक्ते सहज योगिनी विशेष लघु वयसि एव पितृवियोगम् अनुभूतवती तस्याः सप्तादशे वयसि शिक्षिका वृत्तिजीवनम् अकल्पयत् त्रिनवत्युत्तर अष्टादशशततमे वर्षे प्रवृत्ते विश्वधर्मसम्मेलने स्वामी विवेकानन्दस्य वचोभिः सा प्रभाविता जाता स्वामी विवेकानन्दः एलिजाबेथ सोदर्याः सेवागुणम् अपि भारतस्य विषये विद्यमानं प्रीतिगौरवं च अभिजानन् ताम् निवेदिता इति नूतननाम्ना सम्मानितवान् भारतं प्रति आह्वयत् अपि भगिनी निवेदिता भारतम् आगतवती अत्रत्य संस्कृतिम् अपि अङ्गीकृतवती तदनन्तरं तया माता शारदा देव्या सह मेलनं प्राप्तम् श्रीमातुः मेलनं भगिनी निवेदितायै तस्याः कृतिषु अत्यन्तं सफलताम् आनयत् महिलानां विद्याभ्यासं विना समाजस्य अभ्युदयं न प्रवर्तते इति विचिन्त्य निवेदिता कलकत्ता नगरे प्रप्रथमतया बालिकानां शालामेकाम् आरब्धवती तदारभ्य भारते अधुनापि अनेकाः निवेदिता बालिकाशालाः विलसन्ति विचिन्त्य समाजोन्नति विरच्य वनिता जागृति विचित्य प्रायः अष्टनवत्युत्तर अष्टादशशततमे वर्षे कलकत्तानगरं परितः दुरादृष्टवशात् प्लेग् कालरा इत्यादयः रोगाः प्रसृताः तदा सधैर्यं निवेदिता रुग्णानां सेवां नितान्तं सहनया अकरोत् विदेशीयमहिला अस्माकं भारते
वीथीनां मार्जनम् अपि अकरोत्। एतादृशं सेवाभावं प्राप्तवन्तः कियन्तः जनाः स्युः? भगिनी निवेदितायाः कार्यम् अस्माभिः चिरं स्मरणीयं खलु? विबुधलोककाङ्क्षिणी विमलमा